ॐ श्री गुरुभ्यो नमः ॐ श्री गुरुभ्यो नमः ॐ श्री गुरुभ्यो नमः शरीरं स्वरूपं तथा वाक्कलत्रं यशश्चारु चित्तं धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धव सर्वमेतत् हि जातम् मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् षडङ्गादिभेदो मुखे शास्त्र विद्या कवित्वादि गत्यं सुपत्यं करोति मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्य स्वदेशेषु धन्य सदाचार वृत्तेषु मत्तो न चान्य मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् यतो मे गतं दिक्षु दानः प्रताप जगद्वस्तु सर्वं करे यत् प्रसादात् मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् न भोगेन योगेन वा वाजिराज न कान्तामुखे नैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् अनन्येन वा स्वस्य गेहेन कार्ये न देहे मनोवर्तते मे कलये मनश्चेन लग्नं गुरोरन्धि पत्नी ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठे पुण्यदे यत् ब्रह्मचारी च गे